देवानां पुरोहिता पूर्वोऽध्यो देभ्यो जातो नमः रोजं जयन्तो देवा विदारसदेवा अधनवदय श्रीजते लक्ष्मी संज्ञा अहोरात्रे आसवे निषदाने रोमविषयो व्याप्तं ईघाणावङ्कः सर्वलोक ईघाणमहारिहो वा आधवज्ञान विमो वीर भीमो घनः घनायो श्रीश्रीतो निमिषेकवीरादगं सेना अयं सामिन्द्र अशनेनानुजं सुर्णायजगारे सहवदनं जितो नातिहृते सदासागजं सागिरीता षष्टायुध इन्द्रोगेण सागं शत सोमपावाहुदन्ता भगवती हिन्दा बृहस्पति बृहस्पति वरिणीयाननेन रक्षोहामित्रा अपबाधमाना प्रबन्धजतसेना परिमणो जिधानेन तस्मात् मेधुविदारत्नामल्विग्रह इन्द्रवीरा प्रवीरा धद्रवान् वाणी सहस्रवान् मुद्रा अभिवीर।